सर्वेषाम् अस्यां कार्यशालायां हार्दिकं स्वागतमस्ति। भवन्तः जानन्ति यत् वयम् अत्र उपस्थिताः स्मः यत् स्वकीय ज्ञाने संवर्धनं करणार। स्वकीय ज्ञाने संवर्धनं कथं कुर्याम एतदर्थम् एव अद्यतन यत्किमपि विषयः अस्ति अत्र भवान् पश्यति किं लिखितमस्ति राष्ट्रीय पाठ्यचर्यायाः महत्वपूर्णं सिद्धान्तम्। तर्हि विषयस्य उपस्थापनात् पूर्वं किञ्चित् अहं प्रष्टुमिच्छामि। महोदय, भवतः नाम किम्? मम नाम सत्यकाम आर्य। भवतः नाम सत्यकाम आर्य। भवतः नाम महोदय? अहं तु रामेश्वर शर्मा अस्मि। भवतः नाम महोदय? राजेश कुमार झा। भवत्याः नाम किम्? भवत्याः नाम महोदय? भवत्याः नाम महोदय? भवतः नाम किम्? मम नाम आशुतोष कुमार झा। उत्तमं। तर्हि वयं मिलित्वा प्रयासं करिष्यामः यत् कथं संस्कृतविषयम् अधिकृत्य स्वज्ञाने संवर्धनं कुर्यामः एतदर्थं वयम् अत्र उपस्थितो स्मः। महोदय, भवन्तः जानन्ति किमपि पाठनात् पूर्वं पाठ्यक्रमः परमावश्यकः विद्यते न खलु? पाठ्यक्रमः किमर्थम् आवश्यकमस्ति? स्वस्वविचारान् एकस्मिन् पृष्ठे लिखतु। स्वस्वविचारान् पाठ्यक्रमः किमर्थं भवति लिखित्वा मह्यं ददातु। आशा से भवन्तः लिखिष्यन्ति। एकस्मिन् पृष्ठे भवन्तः लिखन्तु पाठ्यक्रमः किमर्थम् आवश्यकम्। लिखन्तु। भवान् तावत् वर्णयतु। लिखन्तु पाठ्यक्रमः किमर्थम् आवश्यकम्। स्वस्वविचारान् लिखन्तु। कारणमस्ति अस्योपरि शोधस्य परमावश्यकता विद्यते खलु। साम्प्रतं सर्वत्र जगति मया दृश्यते यत् पाठ्यक्रमस्य समुचितनिर्माणं यदि न भवति तर्हि छात्रेषु सम्यक्तया ज्ञानस्य अवधानमपि न भविष्यति। छात्रेषु ज्ञानस्य सम्यक्तया यत्किमपि वयं दातुम् इच्छामः तस्य उपस्थापनं तस्य मनसि न भवति मया यत् प्रतीयते। एतदर्थं पाठ्यक्रमस्य आवश्यकता किमर्थमस्ति? महोदय, स्वमुखात् एव वदतु। महोदय, महोदय वदतु। महोदय वदतु। अत्र आगत्य वदतु महोदय। पाठ्यक्रमस्य आवश्यकता का? सबको मेरा नमस्कार। चंदन सर ने ये प्रश्न खड़ा किया है कि छात्रों के लिए खास करके किसी भी विषय में पाठ्यक्रम की आवश्यकता क्या है। तो पाठ्यक्रम की निश्चित रूप से आवश्यकता सबसे पहले तो विषय वस्तु के वर्गीकरण के लिए पाठ्यक्रम चाहिए। छात्रों के शिक्षण स्तर के आधार पर विषय वस्तु निश्चित करना सबसे ज्यादा जरूरी होता है और पाठ्यक्रम यही काम करता है। तभी जाकर के छात्रों का समुचित विकास संभव है। अन्यथा छात्रों का स्तर कुछ होगा, विषय वस्तु कुछ होंगे और फिर वह या तो बच्चों के लिए वो बहुत ही ज्यादा क्लिष्ट हो जाएगा या तो बहुत ही सरल हो जाएगा
और दोनों अर्थों में पठन पाठन या शिक्षण व्यवस्था बेकार हो जाए, क्योंकि अगर ज्यादा क्लिष्ट होगा तो भी बच्चे विषय वस्तु से दूर भागने की कोशिश करेंगे, उसके लिए वो उबाऊ होगा, मुश्किल होगा। और अगर ज्यादा सरल हो गया है तो भी बच्चे उसे इसलिए ध्यान नहीं देंगे कि उसे ये पता है कि ये तो मेरे लिए बहुत ही हल्की चीज। तो एक तरह से ये इसकी आवश्यकता जरूर पाठ्यक्रम के रूप में पड़ती है। दूसरा, शिक्षण पद्धति को वैज्ञानिकता प्रदान करने के लिए भी पाठ्यक्रम की आवश्यकता हो। क्या किसी भी वस्तु के लिए या किसी भी संदर्भ के लिए हम किन उपकरणों के माध्यम से उस वस्तु को बच्चों के समक्ष प्रस्तुत करें ताकि वो बच्चों के लिए रुचिकर भी हो, आकर्षक भी हो और प्रेरणादायी भी हो। तो वैज्ञानिकता प्रदान करने के लिए भी पाठ्यक्रम आवश्यक है। और दूसरा जो पाठ्यक्रम का एक ये रहता है, हम लोग पाठ्य योजना में भी इसकी चर्चा में भी हम लोग कर चुके हैं कि पूर्ण ज्ञान से बच्चों को जोड़ना और फिर उसके लिए आगे उसको लेकर जाना, ये पाठ्यक्रम, इसमें हम पाठ्यक्रम हमारी बहुत ज्यादा मदद करता है और बच्चों को इससे निश्चित रूप से पाठ्यक्रम की आवश्यकता भी है और इसको बच्चों की सफलता के लिए आवश्यक भी है। धन्यवाद महोदय। परंतु एकं प्रश्नम् अस्ति, पाठ्यक्रमस्य निर्माणं कथं भवति? कोऽपि वक्तुं शक्यते वा? पाठ्यक्रमस्य निर्माणं पाठ्यपुस्तकम् आधारीकृत्य छात्राणां मनसि कथं देयमस्ति अस्य अवधानं कृत्य विषयाणाम् उपस्थापनं भवति पाठ्यक्रमे। परन्तु वयं कथं कुर्मः? कस्यापि पार्श्वे अस्य उत्तरः अस्ति? समस्यात्मकं प्रश्नमस्ति। तर्हि एतदर्थम् एव अद्यतन मम विषयः अस्ति राष्ट्रीय पाठ्यचर्यायाः महत्त्वपूर्णसिद्धान्तः। एतदर्थं मया एतत् विषयं गृहीतम्। एतदर्थं यत् वयं यदा कदापि पाठ्यक्रमस्य निर्माणं कुर्यामः तर्हि एतेषां बहवः बिन्दवः सन्ति, तेषाम् उपरि ध्यानम् अस्माभिः निश्चयेन दातव्यम्। पाठ्यक्रम निर्माणसमये कोऽपि त्रुटिः न भवेत्, येन छात्राः स्व-अध्ययने निरताः भवेयुः। छात्राः निरताः भवन्ति कदा? यदि वैज्ञानिक दृष्ट्या सैद्धांतिक दृष्ट्या पाठ्यक्रमस्य निर्माणं न भवति तर्हि व्यवधानम् आगच्छति। एतदर्थं ध्यानेन पश्यन्तु, राष्ट्रीय पाठ्यचर्यायाः रूपरेखा भारतस्य शिक्षायाः अधिष्ठानम् अस्ति। भारतस्य शिक्षायाः अधिष्ठानम् अस्ति। या निर्धारयति यत् देशस्य बालानां किं कथं च शिक्षेत्। अधोलिखितानि प्रत्येकं बिन्दोः विस्तृतं विवरणम् अस्ति। भवन्तः पश्यन्तु, लिखितमस्ति उद्देश्यः, भूमिका च, लक्ष्यं च कार्यं च। एतदर्थमेव भारतसर्वकारेण NCF नियुक्तः। बहवः जनाः तत् नियुक्तः NCF मध्ये। तेषां मुख्यलक्ष्यम् अस्ति यत् शिक्षां बालानां चिन्तनं शक्तेः अनुरूपं कर्तुं रत्नेन निवृत्त्यर्थम् अर्थयुक्तम् अधिगमं प्रोत्साहयति।
एषः केवलं पाठ्यपुस्तकस्य विषयं न निर्दिशति, अपि तु शिक्षणपद्धत्याः मूल्याङ्कनं शिक्षकेभ्यः प्रशिक्षणं च अपि निर्देशयति। वयम् अत्र उपस्थिताः स्मः। किमर्थम् उपस्थिताः स्मः? एषा अपि यत्किमपि कला प्रचलिता प्रयोगशालायाः अथवा कार्यशालायाः सम्यक्तया आयोजनं भवेत्, सर्वेषु विद्यालयेषु भवेत्। किमर्थम्? एनसीईआरटी इत्युक्ते राष्ट्रीयपाठ्यचर्यायाः दानमस्ति, योगदानमस्ति। राष्ट्रीयपाठ्यचर्यायाः योगदानमस्ति, येन वयम् अत्र मिलित्वा कार्यशालायाः विस्तृतव्याख्यानं सम्यक्तया कुर्मः। वयं मिलित्वा कुर्मः, वयं स्वकीयज्ञानं वयं मिलित्वा आदानप्रदानं कुर्यामः। किमर्थं? छात्रहिताय, छात्रेषु ज्ञानसंवर्धनाय तथा च स्वकीयज्ञाने अपि संवर्धनं करणार्थम् अत्र वयम् उपस्थितो स्मः। तर्हि आगच्छन्तु, विकासप्रक्रिया याः रूपरेखया भारतदेशे अद्यावधि पञ्चवारम् एनसीएफ रूपरेखा परिवर्तिता अस्ति, येन समयानुसारं च आवश्यकतानुसारं च शिक्षां समुचिततया अनुकूलयति। अवसरानुगुणं व्यवस्थानुगुणं राष्ट्रीयपाठ्यचर्यायाः रूपरेखायां परिवर्तनं भवति। ध्यानं यच्छन्तु, अत्र एनसीएफ सर्वप्रथमम् आगतं। कदा आगतं एनसीएफ सर्वप्रथमं? तर्हि साम्प्रतं यत् किमपि प्रचलति, पञ्चमः एनसीएफ अस्ति। यतोहि एतेषाम् उद्देश्यं भिन्नाः सन्ति। एतेषाम् उद्देश्यं बालकेन्द्रितव्यावहारिकजीवनं कला भवेत्। सर्वप्रथमम् आसीत् राष्ट्रीयपाठ्यचर्यायाः उद्देश्यं। तदनन्तरं किं जातं? बालकेन्द्रितव्यावहारिकजीवनं, विज्ञानं, प्रौद्योगिकी च। तदनन्तरं बालकेन्द्रितव्यावहारिकजीवनं, विज्ञानं, प्रौद्योगिकी समावेशी सामाजिकन्याय। तदनन्तरं किं जातं? भवन्तः पश्यन्ति यत् बालकेन्द्रितव्यावहारिकजीवनं, विज्ञानं, प्रौद्योगिकी समावेशी सामाजिकन्याय। अग्रे एनसीएफ मध्ये किं जातं? भवन्तः पश्यन्तु, अत्र लिखितमस्ति। भवन्तः पश्यन्ति अथवा न? द्रष्टुं शक्यते? पश्यामः। तर्हि निश्चयेन अवगमनमपि भविष्यति यदि द्रष्टुं शक्यते। एनसीएफ इत्यस्य विशेषताः निर्माणवादी पद्धते बालकाः केवलं ज्ञानं न ग्रहीष्यन्ति, अपि तु स्वानुभवेन तत् स्वयमेव निर्मास्यन्ति। यथा विज्ञानविषये यत्किमपि पाठनं भवति, पूर्वं यत्किमपि पाठनं जातं विज्ञानविषये, तत् तु केवलं स्मरणेन एव कार्यं प्रचलति स्म। संस्कृतविषये अपि केवलं स्मरणेन एव कार्यं प्रचलति स्म। यथा बालकाः स्मरन्ति स्म, बालकः बालकौ बालकाः, बालकं बालकौ बालकान्, येन प्रकारेण स्मरणं करिष्यन्ति स्म छात्राः पूर्वमेव। परन्तु अनन्तरं किञ्चित् कालात् अनन्तरं किं जातं? बालकः पठति, बालकौ पठतः, बालकाः पठन्ति। एवमेव
व्यावहारिकी शिक्षा संजाता तर्हि किं जातं छात्राः स्वस्तरानुगुणं स्वमनसि सम्यक्तया अवधानं दत्त्वा तत्र विषयस्य अवगमनं कुर्वन्ति। छात्राः कुर्वन्ति किं कुर्वन्ति विषयाणाम् अवगमनं तर्हि कथं स्व अनुभवेन तत् स्वयमेव निर्मास्यन्ति। मातृभाषायाम् अध्यापनं बालानां चिन्तनशक्तिः सम्प्रेषणकौशलं च मातृभाषायाम् उत्तमं विकसितं भवति। गतिविधि आधारित शिक्षा कथं भवेत् एतदर्थं किम् आवश्यकमस्ति किम् आवश्यकमस्ति अधुना साम्प्रतं सर्वेषु विद्यालयेषु एवमेव प्रचलति अथवा न प्रचलति मया न दृष्टं, परन्तु यत्किमपि राष्ट्रीयपाठ्यचर्या कथयति अहं तु स्वकीयविद्यालये करोमि। यथा बालकः उत्तिष्ठतु बालिके उत्तिष्ठतां बालिके उत्तिष्ठतां एवमेव व्यावहारिकी शिक्षा भवेत्। एवमेव छात्रेषु ज्ञानं देयमस्ति। गतिविधि आधारित शिक्षा एवमेव भवति। शिक्षां खेलतया प्रयोगेन च समन्वयन्ति। खेलतया किमर्थं कथं सुधाखण्डः एषः सुधाखण्डः एषः कः सुधाखण्डः। खेल माध्यमेन यदि वयं गायन माध्यमेन यदि वयं पाठयेम तर्हि छात्राः रुचिं नीत्वा पठनपाठनं करिष्यन्ति। एतं निधाय पाठ्यचर्यायाः पाठ्यक्रमस्य निर्माणं परमावश्यकम्। एतदर्थम् अधुना यत्किमपि पाठ्यक्रमः अस्ति इत्युक्ते सिलेबस् अस्ति तत्र लिखितमस्ति परियोजना कार्यम् अवश्यमेव दातव्यम्। परियोजना कार्यम् आगतं कुतः इतः राष्ट्रीय पाठ्यचर्यायाः यत्किमपि उद्देश्यमस्ति तं निधाय आगतं। किं परियोजना कार्यं डू इट योरसेल्फ लिखितं भवति। सामाजिक न्यायः च समानताः शिक्षास्त्रेभ्यः समानरूपेण लभ्या स्यात्। वर्ग जाति लिंग प्रदेश भेदाः न बाधकाः स्युः। एतदर्थमेव एवमेव चिन्तनं कारयित्वा एवमेव चिन्तनं कृत्वा अस्माभिः पाठ्यक्रमस्य निर्माणं कुर्यामः। यतोहि भवन्तः जानन्ति यत् विद्यालयेन लिखितं तत्र न भवति रामशब्दरूपः। किमर्थं न भवति रामशब्दरूपः? सामाजिक न्यायः च समानता शिक्षास्त्रेभ्यः समानरूपेण लभ्या स्यात्। वर्ग जाति लिंग भेद प्रदेश भेदाः न बाधकाः स्युः। एतदर्थम् एव तत्र रामशब्दस्य स्मरणम् अपरमावश्यकं न वर्तते। यतोहि बहवः छात्राः कथयन्ति एषः शब्दः तु रामः अस्ति, अहं रामस्य उच्चारणं न कारयिष्यामि। रामः प्रथमः एवमेव अहं न वदिष्यामि। तर्हि वदतु बालकः बालकाः प्रथमः। एवं यदा बालकः
अवगमनं गच्छति तर्हि रामः अपि अवगमनं भविष्यति अनन्तरम् एतदर्थं बालकशब्दस्य तत्र निरूपणं भवति दत्तमस्ति अवगतं वा अवगच्छति न वा अब मनसि आगच्छति रामशब्दरूपं किमर्थं न दत्तं तत्र तर्हि शिक्षकः सहायकः एव पश्यति केवलं ज्ञानदातृरूपेण न अपि तु प्रेरकः मार्गदर्शकः च यतोहि सर्वे जनाः कथयन्ति यत् शिक्षकस्य उद्देश्यं केवलं पाठनमस्ति परन्तु सर्वथा अनुचितमस्ति शिक्षकस्य उद्देश्यं केवलं विषयस्य पाठनं न अस्ति अपि तु परामर्शदातारूपेण अभिभावकरूपेण अपि छात्राणां कृते सुलभा भवेत् एतद् कालानुगुणं यत्किमपि उद्देश्यमस्ति अत्र लिखितमस्ति अस्य नवीनशिक्षानीतेः पंच त्रीणि त्रीणि चत्वारि प्रणाली संरचना भवन्तः पश्यन्ति यत् प्रारम्भिकस्तरे फाउंडेशनल वर्षः खेलाधारित शिक्षा भाष्य गणितीय च कौशल मिडिल एकादशतः चतुर्दश वर्षपर्यन्त विषयाणां विस्तारः परियोजनाधारित शिक्षण सेकेंडरी मध्ये उच्च माध्यमिक मध्ये विषयाणां विकल्पः बहुविषय शिक्षा बोर्ड परीक्षाणां रचिता परीक्षा केवलम् अंतिमं मूल्यांकनं न स्युः सततं शिक्षा प्रक्रियायाः भागः शिक्षा सतत प्रक्रिया अस्ति यावत् वयं जीवनं यापनं करिष्यामः तावत्पर्यन्तं वयम् अध्ययनं करिष्यामः शिक्षायाः उद्देश्यमपि एवमेव अस्ति एतदर्थं नवीनविषयाः बहुभाषिकता संगणकसहितं कृत्रिमबद्ध बुद्धिमत्ता जीवनकौशलानि च पाठ्यक्रमेषु समाविष्टानि साम्प्रतं जीवनकौशलानि पाठ्यक्रमेषु समाविष्टानि एतं विधाय तत्र DAV विद्यालये यत्किमपि पाठ्यपुस्तकमस्ति तत्र वर्णितमस्ति क्रोधेन कार्याणि न सिद्ध्यति एतं विधाय पाठ्यपुस्तके लिखितमस्ति चित्तं मनोहारी च वशं दुर्लभः एवमेव पुस्तकानामपि पाठस्य निर्माणं पुस्तकेषु अपि पाठस्य उपस्थापनं यत्किमपि भवति सर्वाः एतस्याः अनुसरणं कुर्वन्ति राष्ट्रीय पाठ्यचर्यायाः एव अनुसरणं कुर्वन्ति परीक्षा केवलम् अंगदायिनी न अपि तु बालस्य शिक्षायाः गुणवत्ता ज्ञातुं संसाधनं साम्प्रतं यत्किमपि प्रचलति तेनेपि भवन्तः जानन्ति नवीनशिक्षानीतेः स्वरूपं सर्वे जानन्ति बहवः जनाः एतस्य विषये स्वविचारान् समुपस्थापिताः अकुर्वन् कालान्तरे परन्तु संस्कृतभाषायां कोऽपि न कृतवन्तः एतदर्थम् अद्य अहम् उपस्थास्यामि संस्कृतभाषायां NCF नवीनशिक्षानीते कथं भवेत् कथं ज्ञानप्रदानं कुर्यामः एतं विधाय तर्हि पश्यन्तु NCF निर्माणं केन निर्मितं सर्वेषां जिज्ञासा अस्ति न सर्वेषां जिज्ञासा अस्ति वा NCF निर्माणं केन निर्मितं केन कृतं NCF निर्माणं प्रक्रिया
ऐसा रूपरेखा एनसीईआरटी राष्ट्रीय शैक्षिक अनुसंधान परिषद प्रशिक्षण द्वारा परिषद इत्यनेन निर्मिता। शिक्षाविदः शिक्षकाः पालकाः छात्राः राज्य प्रशासकाः च अस्य निर्माणे भागं गृह्णन्ति। ततः भारतस्य शिक्षामन्त्रालयेन अनुमोद्य सर्वत्र प्रसारितं भवति। सर्वे शिक्षकाः स्वस्वविचारान् तत्र उपस्थापनं कुर्वन्ति। तदनन्तरं आयोगस्य संरचना भवति। ते उत्तमाः किं सन्ति, उत्तमाः विचाराः यत्किमपि भवन्ति तेषां तत्र उपस्थापनं भवति। तर्हि आगच्छन्तु। एक चीज और सर, इसमें आपको एक सच्चाई बताते हैं अस्तु कि जो से कि ये सबसे बड़ा जो है सो वो हम ऐसे चर्चा कर रहे हैं, एक तथ्य की बात बता रहे हैं। ये जो सिलेबस, ये क्या कहते हैं, करिकुलम फ्रेमवर्क, नेशनल करिकुलम फ्रेमवर्क एनसीईआरटी तो है, लेकिन अपने देश का सबसे बड़ा दुर्भाग्य क्या रहा है कि सन 2000 तक इसके जो भी फ्रेमवर्क के सदस्य थे ना, वो कॉलेज के शिक्षक होते थे, रिसर्चर्स होते थे, और वो फ्रेम करते थे एलकेजी, क्लास 8, क्लास 10 का सिलेबस, जिनको कि वर्षों से इन क्लास में खड़े होने का जीरो अनुभव था। और ये जो एनईपी 2020 आया है, उसके बाद से सरकार ये प्रतिबंधित कर दिया कि अगर कोई नर्सरी, एलकेजी, प्राइमरी का कोई सिलेबस फ्रेमवर्क में जाएगा तो वही टीचर जाएगा जो लंबे समय तक उस क्लास को अनुभव कर रहा है। और ये एक सबसे ऐसी परिस्थितियां थी ना, जिसके चलते कि हमारी शिक्षा व्यवस्था और समाप्त हो गई कि जिसको अनुभव ही नहीं है उस क्लास में पढ़ने का तो अलग चीज है, अब वो उस क्लास का सिलेबस फ्रेम कर रहा है, तो इससे ज्यादा दुर्भाग्य की बात क्या हो सकती है। हाँ, और उसमें वही लोग होते थे जिनका मंत्रालय तक पहुंच होता था, नॉमिनेट हो जाते थे किताबों में। महोदय, परंतु अत्र अस्माभिः स्वकीय ज्ञाने संवर्धनं परमावश्यकं। ज्ञाने यत्किमपि आसीत्, यत्किमपि अस्ति, यत्किमपि भवेत्, अस्योपरि निश्चयेन अस्माभिः चिन्तनीयं वर्तते। यत् सर्वे जनाः उत्सुकाः भवन्ति यत् किम् आसीत्, किं भविष्यति, किं प्रचलति, सर्वे संसुकाः भवन्ति यत् कथं पाठयेम। तर्हि आगच्छन्तु, ध्यानपूर्वकं अत्र स्वकीय अवधानं यच्छन्तु। छात्राः स्वयमेव कार्यं कर्तुम् उद्यताः भवेयुः। किन्तु पाठ्यक्रमस्य चन्दन जो महोदय, किन्तु प्राक् यदा गुरुकुलीय शिक्षा आसीत् तेषां सर्वेषां क्रियाकलापानां च उद्वहनं भवितुम् आसीत्। निश्चयेन एतदर्थम् एव अत्र एनसीएफ आगतं, नूतनः एनसीएफ आगतं। किमर्थं? यत् गुरुकुलीय प्रणाल्याः उद्देश्यम् आसीत् चतुष्षष्टिकलायाः यत् विकासं तत्रैव वनस्थल्याम् अभवत्, तत्तु सर्वकारस्य यद् इच्छा अस्ति कि विद्यालयेषु भी तेषां संस्काराणां निर्वहनं भवेत्। एतदर्थमेव धर्मशिक्षकरूपेण डीएवी विद्यालये महोदयः नियुक्तः। डीएवी विद्यालये एतदर्थम् एषा व्यवस्था वर्तते यत् नैतिकशिक्षायाः पाठनं भवति। नैतिकशिक्षायाः पाठ्यपुस्तक अस्ति। छात्राः स्वयमेव कार्यं कर्तुम् उद्यताः भवेयुः। छात्राः सक्रिय अधिगमकर्तारः भवेयुः। छात्राः अवसरी चिन्तनं
कर्तुम् उद्यताः भवेयुः। छात्राणां सर्वाङ्गीण विकासः भवेत्। छात्रेभ्यः भयमुक्त वातावरणं प्रदानं भारं विना शिक्षणम्। एते विचारान् एते यत्किमपि लिखितं सन्ति सामाजिकजीवनेन सह सम्बन्ध स्थापनं रटनपद्धतेः न्यूनात् न्यूनप्रयोगाः मूल्याङ्कनाय बहुविधविकल्पाः स्युः। पाठ्यपुस्तकात् वास्तविकजीवनं प्रति प्रजातान्त्रिक राष्ट्रहिताय शिक्षा। पूर्वं यत्किमपि आसीत् भवन्तः जानन्ति यत् पूर्वं पठतु निश्चयेन पठनं करोतु एव, परन्तु साम्प्रतं किं जातं? साम्प्रतं प्रजातान्त्रिक राष्ट्रहिताय शिक्षा अभवत्। पाठ्यपुस्तकात् वास्तविकजीवनं प्रति विषयाणाम् उपस्थापनं सञ्जातम्। एतदर्थम् एव अष्टम्यां कक्षायां APJ अब्दुल कलाम महोदयस्य जीवनं वर्णितं। पुनः पूजास्थानं तत्र वर्णितमस्ति। तर्हि अग्रे पश्यन्तु। राष्ट्रीय अध्यापक शिक्षा परिषद द्वारा यत्किमपि निष्पादनं सञ्जातम् आजीवनम् अधिगमनं नूतनं चिन्तनं व्यावसायिकविकासश्च छात्रेषु मनसि अस्माभिः दातव्यं किम्? अध्यापकेभ्यः समयनिर्धारणमपि सञ्जातम्। अभिन्यासपत्रं प्रश्नपत्रनिर्माण निर्देशाः। यत् पूर्वं किम् आसीत्? प्रश्नपत्रे निर्देशाः न भवन्ति स्म। प्रश्नपत्रे निर्देशाः सामान्यनिर्देशाः न भवन्ति स्म, परन्तु साम्प्रतं किं प्रचलति? साम्प्रतं प्रचलति एकपदेन उत्तरत्, पूर्णवाक्येन उत्तरत्। साम्प्रतं एकपदेन उत्तरत्, पूर्णवाक्येन उत्तरत्, उचितं विकल्पं चिन्त एवमेव लिखितं भवति साम्प्रतं। किमर्थम्? एतं विहाय किं विहाय? अधिक प्रश्नपत्र निर्माण निर्देशाः। भारते कीदृशी शिक्षा व्यवस्था भवेत् इति बोधयति। भारते कीदृशी शिक्षा भवेत् इति बोधयति राष्ट्रीय पाठ्यचर्या। पुनः पश्यन्तु, NCERT द्वारा राष्ट्रीय पाठ्यचर्यायां ICT डिजिटल सामग्री प्रयोगः सम्यक्तया भवेत्। शिक्षकाय परमावश्यकम् अस्ति। साम्प्रतं किं प्रचलति? कोऽपि शिक्षकः आगच्छति कक्षायां, सः पाठयितुम् अपि इच्छति, तर्हि कोऽपि कथयति यत् संस्कृतशिक्षकः अस्ति, सः सङ्गणकस्य विषये किमपि न जानाति, एतदर्थं किञ्चित् अवरोधमपि करिष्यति। एतदर्थं सम्यक्तया तस्य मनसि भयं भवति। एतदर्थम् अस्माभिः एतस्य ज्ञानम् अर्जनं परमावश्यकम् अस्ति। ICT डिजिटल सामग्री प्रयोगः कथं कुर्यामः? प्रतिदिनं वयं एक्स्प्लोर् इति अर्थे यत् वयं किमपि चिन्तनं कुर्यामः, प्रतिदिनं नूतनं ज्ञानस्य अवधानं करिष्यामः, तर्हि निश्चयेन भविष्यति। अत्यन्तं सरलः अस्ति ICT डिजिटल सामग्री प्रयोगः। अधिगमस्य कृते अधिकाधिक अवसरः। कला एकीकरण, क्रीडा एकीकरणं, शारीरिक विकासः, जीवन कौशल विकासः, आंतरिक विकासः छात्रेषु भवेत्। एतं विधाय राष्ट्रीय पाठ्यचर्यायाः निर्माणं सञ्जातम्। मित्राणि, प्रिय शिक्षकाः, भवन्तः जानन्ति NCERT द्वारा लिखितं पुस्तकमस्ति रुचिरा। तर्हि DAV विद्यालय द्वारा
यत्किमपि पुस्तकम् अस्ति तस्य नाम अपि अस्ति सुरभि। सुरभि पाठ्यपुस्तकम् अस्ति। तर्हि छात्राणां मानसिक स्तरानुगुणम् एव विषयस्य उपस्थापनं तत्र कृतम्। पाठ्यचर्या इत्यस्य अभिप्रायः कः? सर्वे जनाः जानन्ति पाठ्यानां चर्या इति पाठ्यचर्या। पाठ्यानां चर्या इति पाठ्यचर्या। चर्या अर्थात् आचरण विधि व्यवहारः च। आचरण विधि व्यवहारः च। शिक्षायाः उद्देश्यमपि एवमेव अस्ति। शिक्षायाः उद्देश्यं किम् अस्ति? यत्र छात्राः ज्ञानं प्राप्य स्वमनसि स्वविवेकेन कोऽपि कार्यं कुर्युः। छात्राः यत्किमपि कुर्युः स्वविवेकेन स्व नैतिकमूल्यानां स्वमनसि यत्किमपि नियमाः वर्तन्ते तेषां स्वमनसि निधाय एव कार्यं कुर्युः। तर्हि शिक्षकोद्देश्यानां लक्ष्याणां च साधनस्य आचरणविधिः अस्य फलितार्थः। साधनस्य आचरणविधिः इति अस्य फलितार्थः। एतदर्थम् अस्माभिः पाठ्यचर्यायाः निर्माणं परमावश्यकम्। यत्किमपि सर्वकारेण प्रदत्तमस्ति। पाठ्यचर्यायाः उद्देश्यानि किमस्ति? सर्वप्रथमं पाठ्यक्रमस्य निर्माणं। पाठ्यक्रमस्य निर्माणं, तदनन्तरं गतिविधिना शिक्षणं, तदनन्तरं प्रक्रियाद्वारा पाठ्यसहगामी क्रियायाः निष्पादनं कृत्वा तर्हि वातावरणस्य निर्माणं कारयित्वा तदनन्तरं मूल्याङ्कनं कृत्वा तत्पश्चात् शिक्षकस्य उद्देश्यानि सफलीभूताः भवन्ति। एतदर्थम् अस्माभिः सर्वदा स्वकीयमनसि ध्यानम् अवधेयमस्ति। पाठ्यचर्यायाः उद्देश्यानि कानि सन्ति? पुनः आगच्छन्तु। पाठ्यचर्यायाः निर्माणतत्त्वानि के सन्ति? शिक्षकोद्देश्यानि, शिक्षोद्देश्यानि, पठनीयाः विषयाः, सामग्रीचयनं, शिक्षणविधेः चयनं, मूल्याङ्कनविधिः, मूल्याङ्कनाय सामग्री। प्रियमित्राणि, प्रियशिक्षकाः, भवन्तः जानन्ति यत् स्वकीय विद्यालये अपि स्वकीय यत्किमपि व्यवस्था अस्ति तत्रापि DAV-CNC द्वारा याचितं किं सर्वे शिक्षकाः स्वहस्तलिखित एका कथा निर्माय तत्र प्रेषयन्ति। एका कथा कोऽपि यदि शुक्ति निर्मिता, कोऽपि यदि गीतं निर्मिता, कोऽपि गीतं निर्मितं तर्हि गीतस्य अपि श्लोकस्य अपि कथायाः अपि तत्र उपस्थापनं कुर्वन्तु। येन DAV आगामी वर्षे अथवा अस्मिन् वर्षे एव पुस्तकस्य विमोचनं करिष्यन्ति। DAV द्वारा सन्देशं दत्तं यत् शिक्षकाणां प्रति एवमेव सन्देशं प्रसारणं कुर्युः। एतदर्थम् अहं करोमि। DAV विद्यालयः आशा करोति यत् भवान् तत्र दास्यति। एकं लघु नाटकम् अहं किञ्चित् कालात् अनन्तरम् अहं यत् मया निर्मितमस्ति कथा, मया निर्मिता कथा यत्किमपि अस्ति अहं
प्रदर्शनकार्यस्य अग्रे पश्यतु पाठ्यचर्या घटकानि कानि सन्ति पाठ्यचर्यायाः घटकानि छात्राः विद्यालयः वातावरणं शिक्षकाः समाजः राष्ट्रम् एते षट् घटकानि सन्ति एतानि षट् घटकानि सन्ति राष्ट्रीय पाठ्यचर्यायाः ध्यानं परमावश्यकमस्ति सम्यक्तया भवन्तः अवगच्छन्ति पाठ्यचर्यायाः निर्माणं कस्मै भवति छात्राय भवति छात्राः किमर्थं भवन्ति विद्यालयाय भवन्ति वातावरणं किमर्थं भवति विद्यालय वातावरणस्य सुष्ठु वातावरणस्य निर्माणार्थं विद्यालयः भवति वातावरणं समाजे सुष्ठु भवेत् एतदर्थम् एव विद्यालयस्य निर्माणं भवति शिक्षकाः किं कुर्वन्ति वातावरणस्य निर्माणं कुर्वन्ति यत् कुत्रापि शिक्षकाः वसन्ति तत्र समाजे कदाचित् व्यवधानं न आगच्छति कोऽपि समस्या भवति तर्हि शिक्षकं प्रति गत्वा समस्यायाः समाधानम् आगच्छति येन किं भवति समाजस्य निर्माणं भवति तर्हि स्वस्थ राष्ट्रस्य अपि निर्माणं भवति एवमेव विस्तृतपरिकल्पना वर्तते पाठ्यचर्यायाः घटकानि एवमेव सन्ति पाठ्यचर्यायाः स्वरूपं ध्यानेन अवगच्छन्तु पाठ्यचर्यायाः स्वरूपं शिक्षायाः प्रारम्भतः अन्तिमपर्यन्तं प्रचलितः सर्वेपि कार्यक्रमाः पाठ्यचर्यायाम् अन्तर्भवति अर्थात् नामाङ्कनप्रक्रिया प्रारम्भतः अन्तिममूल्याङ्कनस्य परिणामप्राप्तिपर्यन्तं शिक्षा संस्थया आचरिताः सकला अपि क्रिया पाठ्यचर्यायाः अङ्गत्वेन भवन्ति तर्हि अहं प्रष्टुमिच्छामि पाठ्यचर्या पाठ्यक्रमः अनयोः को भेदः कोऽपि वक्तुं शक्नोति तर्हि आगत्य पाठ्यक्रम एक रूपरेखा है, लिखित रूपरेखा है, और पाठ्यचर्या उस लिखित रूपरेखा का जो है प्रदर्शन या व्यवहार। मेरे समझ से तो यही पाठ्यचर्या और पाठ्यक्रम है। अन्य को अभी अत्र तु पाठ्यक्रमः यत् वर्तते छात्राणां कृते अस्ति तस्मिन् लघुबालकानां कृते केन रूपेण पठनं पाठनं भविष्यति तदनन्तरं यत्र तृतीयवर्गे चतुर्थवर्गे छात्राः केन प्रकारेण विद्या अध्ययनं कुर्वन्ति तथैव निर्दिश्य पाठ्यक्रमस्य तु निर्माणं भवति परम् अत्र तु पाठचर्चायाः स्वरूपं यदा छात्राः विद्यालये नामाङ्कनं कुर्वन्ति अन्तिमवर्षे यदा तस्य निस्सारणं भवति निष्कासनं भवति परीक्षां सफलं भूत्वा तो सम्पूर्णं छात्रस्य जीवनस्य यत् रूपरेखा वर्तते तत्तु पाठचर्चायां नेता भवति इत्येव अर्थं वर्तते। बहु सम्यक् महोदयेन उक्तं यत् शिशुकालात् प्रौढावस्थापर्यन्तं छात्राः विद्यालये तिष्ठति तर्हि तस्य कथं शिक्षणं पठनं पाठनं सम्यक्तया भवेत् एतेषां विचाराणां स्वमनसि निधाय पाठ्यचर्यायाः निर्माणं सम्भवन्ति। छात्राणां कृते
सामासिक रूपं वर्तते पाठ्यचर्या संपूर्णं रूपं वर्तते सम्पूर्णरूपं पाठ्यचर्यायाः उद्देश्यं व्यक्तित्वनिर्माणं राष्ट्रनिर्माणं राष्ट्रे सर्वेषां जनानां मनसि सामाजिकविचारधारायाः प्रसारणं च अस्ति। एतदर्थं छात्राः सम्पूर्ण विद्यां प्राप्य नम्राः भवन्ति। यदि सम्यक् ज्ञानं प्राप्स्यन्ति तर्हि नमन्ति फलिनो वृक्षाः नमन्ति गुरुणो जनाः शुष्कवृक्षाश्च कल्काश्च न नमन्ति कदाचन। एवमेव यत्किमपि श्लोकं लिखितमस्ति नीतिशास्त्रेषु तेषां समुपस्थापनं यदि दृश्यन्ते तर्हि निश्चयेन पाठ्यचर्यायाः यत्किमपि उद्देश्यमस्ति सम्पूर्णं भविष्यति। अग्रे पश्यन्तु पाठ्यचर्यायाः स्तरः। द्वे स्तरे पाठ्यचर्यायाः निर्माणं भवति। केन्द्रसर्कारेण राज्यसर्कारेण राष्ट्रीयस्तरे राज्यस्तरे राज्यस्तरे राज्ये यत्किमपि वातावरणं भवति तं निधाय शिक्षकाः एकत्रिताः भवन्ति। तदनुगुणं पाठ्यचर्यायाः निर्माणं कुर्वन्ति। परन्तु राष्ट्रीयस्तरे यत्किमपि भवति सर्वासु भाषासु सर्वासां भाषाणां सम्मानं दत्त्वा तत् निर्माणं सम्भवति। एतदर्थं DAV विद्यालये अपि राष्ट्रीयस्तरे यत्किमपि भवति राष्ट्रीयस्तरे भवति। एतदर्थं पाठ्यचर्यायाः रूपरेखा पाठ्यचर्यायाः आधारः पाठ्यचर्यायाः केन्द्रं पाठ्यचर्यायाः विवरणं ज्ञानं परमावश्यकम्। तर्हि पश्यन्तु पाठ्यचर्यायाः आधारः। पाठ्यचर्यायाः आधारः किं? समाजेन सम्बन्धिताः मान्यताः। सामाजिकमान्यता आधारित सामाजिक संबंधित यत्किमपि मान्यता भवति यत् भवन्तः जानन्ति षष्ठ्यां कक्षायाम् अस्ति सिक्किं प्रदेशस्य सौन्दर्यं। समाजेन सम्बन्धिताः मान्यताः। तर्हि हिन्दीभाषायामपि लिखितमस्ति एकं पाठमस्ति गणेशचतुर्थी तदनन्तरं पोङ्गल्। एवमेव यत्किमपि समाजेन सम्बन्धिताः मान्यताः सम्भवन्ति तेषां पाठ्यचर्यायाः आधारः ज्ञानमीमांसया सम्बन्धितायाः मान्यतायाः। ज्ञानमीमांसा इत्युक्ते यत् सर्वत्र एकं विचारं न सम्भवन्ति। भिन्न भिन्न विचाराः भवन्ति भिन्न भिन्न ज्ञानाः भवन्ति स्तरानुगुणम्। एतदर्थं बहवः सम्बन्धिताः मान्यताः सम्भवन्ति दृश्यन्ते। क्षम्यतां तावत् मीमांसा शब्दस्य अर्थः केन्द्रविद्यालये संस्थाने किं भवितुं शक्यते? ज्ञानमीमांसया। न मीमांसा ज्ञान तो अस्ति सर्वे जानन्ति ज्ञानं किं कर्तव्यं किं न कर्तव्यं। ज्ञानमीमांसा मीमांसा किम् अस्ति? मीमांसा दर्शनमस्ति। दर्शनं नास्ति अत्र विचारः अस्ति। मानक शब्दस्य अर्थः अत्र किं भवितुं शक्यते? मानक शब्दम् अस्ति मीमांसा न तु अत्र तु मीमांसा दर्शनं। मीमांसा दर्शनम् अत्र अस्ति तस्य शब्दार्थः भवितुं कदा किं करणीयं कदा किं न करणीयं कदा किं करणीयं कदा किं न करणीयं तस्य विचारं निधाय सम्बन्धितमान्यता छात्रेभ्यः कृते अस्ति। छात्रेभ्यः मनसि भवितुं शक्यते किं करणीयं किं न करणीयं कदा किं करणीयं कदा न करणीयम्। एवमेव मीमांसायाः अर्थः एवमेव अस्ति। मीमांसायाः उद्देश्यमपि एवमेव अस्ति, तस्य अर्थः अपि एवमेव अस्ति। ज्ञानमीमांसा
ज्ञानमीमांसया सम्बन्धिता अन्यथा आधारीकृत्य पाठ्यचर्यायाः निर्माणं सम्भवति। अधिगमेन सम्बन्धः स्यात्। अधिगमेन सम्बन्धः स्यात् इत्यर्थे यत्र छात्रेषु व्यवहारेषु समुचितं परिवर्तनं भवेत्, येन छात्राः समाजे विद्यालये च सर्वत्र कुशलः भूयात्। छात्रः कुशलः भूयात्। कथं भूयात्? अधिगमेन। यदि सम्बन्धिता पाठ्यचर्या भविष्यति तर्हि छात्राः निश्चयेन अधिगमेन सम्बन्धा मान्यता स्वीकरिष्यन्ति। छात्राः स्वीकरिष्यन्ति। शिशुवातावरणयोः सामञ्जस्यं। शिशुवातावरणयोः शिशु विचारान् अवगम्य वातावरणस्य विचारान् अपि मनसि निधाय सामञ्जस्य स्थापनमपि पाठ्यचर्यायाः आधारः भवति। रूपरेखा किं भवति? रूपरेखा पाठ्यचर्यायाः केन्द्रं। पाठ्यचर्यायाः केन्द्रं भवन्तः पश्यन्तु अत्र अस्त्राधारितानि उद्देश्यानि विषयवस्तून् शैलसिद्धान्तः तथा च व्यवस्थापनसिद्धान्तः समुत्तमविधेः आधारः। समुत्तमसामग्र्याः आधारः मूल्याङ्कनस्य सिद्धान्तः पाठ्यक्रमस्य विवरणं पाठ्यचर्यायाः विवरणं किं विषयवस्तून् शैलसिद्धान्तः तथा व्यवस्थापनसिद्धान्तः पाठ्यक्रमस्य विवरणं प्रस्तावितकक्षागताभ्यासः पाठ्यपुस्तकानि शिक्षण अधिगम सामग्री सहगामी क्रिया मूल्याङ्कनस्य योजना। एतेषां विचाराणां प्रस्तुतीकरणं सम्भवति कुत्र? पाठ्यचर्यायाः रूपरेखायाम्। एतदर्थं राष्ट्रीय पाठ्यचर्यायाः रूपरेखा मार्गदर्शक सिद्धान्ताः एते आसन्। विद्यालयात् बाह्यजीवनेन सह ज्ञानस्य संयोजनं। विद्यालयात् बाह्यजीवनेन सह ज्ञानस्य संयोजनं स्यात्। एतदर्थं मया कक्षासु पाठितं। भवान् विद्यालयात् गत्वा मातरं प्रति उवाच। मातरं प्रति कथयतु, माते कथमस्ति? सम्यक् अस्ति न वा? एवमेव कथयतु। तर्हि छात्राः अध्यापकाः तस्य अभिभावकाः अपि आगत्य मां कथयन्ति, भवान् किं किं पाठयति महोदय? बालकः एवमेव वदति, अहं न अवगच्छामि। तर्हि किमर्थम् एवमेव पाठयति? तर्हि तदा अहं बोधयामि यत् छात्राः प्रथमवारं संस्कृतं पठति पञ्चम्यां कक्षायां, तर्हि तस्य मनसि जिज्ञासा भवति यत् एषः मनुष्यः जानति अथवा न, एषा महिला जानति अथवा न, मम माता जानति अथवा न, मम शिक्षकः ट्यूशन शिक्षकः जानति अथवा न। एतदर्थं प्रश्नाः पृच्छन्ति, महोदय भवतः नाम किं? मम नाम तु चन्दनः, भवतः नाम किम्? एवमेव डैलाग् अपि वदति। एवमेव कुत्रापि क्रीडायामपि वदति, भो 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 विरम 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 विरम, अत्रागच्छ अत्रागच्छ अत्रागच्छ। एवमेव यदि करोति तर्हि हृदये अत्यन्त महदानन्दम् आगच्छति। यत्किमपि मया पाठितं छात्रस्य बाह्यजीवने अपि सञ्जातं। तर्हि पठनं
कंठस्थीकरण प्रणाल्याः मुक्तं भवेत्। एतदर्थं मया पाठितं किम् अहं मां मया मह्यं मत्तत् मम मयि। किन प्रकार अहं मां मया मह्यं मत्तत् मम मयि, मैं मुझको, मेरे द्वारा, मेरे लिए, मुझसे, मेरा, मुझ में कुछ नहीं, किमपि न। एवमेव पाठनीयं वर्तते। यत् कंठस्थीकरण प्रणाल्याः मुक्तः भवेत्, छात्राः गानमाध्यमेन छात्राः स्वव्यवहारानुगुणं पठनं पाठनं कुर्युः। तथा च अत्र पश्यन्तु, पाठ्यक्रमः एतादृशः भवेत् येन बालानां विकासः भवेत्, न तु पाठ्यपुस्तक केन्द्रित पाठ्यक्रमः भवेत्। एतस्य आवश्यकता किमर्थम् अस्ति? भवन्तः पुनः एकवारं स्वमनसि चिन्तनं कुर्वन्तु यत् पाठ्यपुस्तके यत्किमपि वयं पाठयेम तर्हि किं पाठयेम। मया प्रतीयते यत् मूलभूतपरिवर्तनस्य साम्प्रतम् आवश्यकता अस्ति। पञ्चम्यां कक्षायाम् अस्ति, अस्योपरि अनन्तरं चिन्तनं करिष्यामः। कारणमस्ति अन्यः विषयः अस्ति, तर्हि साम्प्रतं यत् किमपि विषयः अस्ति राष्ट्रीयपाठ्यचर्यायाः रूपरेखा तस्य सिद्धान्तमपि अस्ति। एतदर्थम् अस्योपरि केवलम् अहं साम्प्रतं प्रकाशं यच्छामि। भवन्तः ध्यानपूर्वकेण शृण्वन्ति तर्हि अत्यन्तं महदानन्दम् अनुभूयते। अग्रे पश्यन्तु, परीक्षायाः प्रारूपम् अपेक्षानुगुणं परिवर्तनशीलं भवेत्। परीक्षायाः प्रारूपम् अपेक्षानुगुणं परिवर्तनशीलं भवेत्, अपि च कक्षागतगतिविधिः संयोजितं भवेत्। एतदर्थम् एव मूल्याङ्कनप्रक्रियायां प्रोजेक्ट परियोजना निर्माणकार्यं दातव्यमस्ति। तथा च मौखिकी परीक्षा याः अपि मूल्याङ्कनं सम्भवन्ति। तथा च पठनं केन प्रकारेण करोति छात्राः, पठने निपुणः अस्ति अथवा न, लेखने निपुणः अस्ति अथवा न, यत्किमपि प्रस्तुतीकरणे सम्यक् अस्ति अथवा न, सर्वाङ्गीणविकासः छात्रेषु भवति अथवा न, एतं निधाय कक्षागतगतिविधिभिः सह योजितं भवेत्। एतादृशस्य स्वरूपस्य विकासकरणं यत् प्रजातान्त्रिक राजव्यवस्था अन्तर्गतत्वेन राष्ट्रीयचिन्ताः समाहिताः भवेयुः। राष्ट्रीयचिन्ताः समाहिताः भवेयुः। एतदर्थमेव विद्यालये पाठितमस्ति। प्रगच्छति प्रगायमानभिवन्दनं स्वजन्मभूमिरक्षणे प्रयच्छति जीवनं। शिरः कुरु समुन्नतं तवस्तु मा क्वचिद्भयं। पुरः प्रगच्छति प्रगायमानभिवन्दनं। हृदयेषु कौशलं प्रवर्धतां मनोबलं। सुनिश्चितजयस्य कुरु स्वधर्मपालनम्। एतदर्थम् एव राष्ट्रीयचिन्ताः समाहिताः कृतवन्तः। यः कोऽपि पाठ्यपुस्तकस्य निर्माणं कृतवन्तः ते राज्यव्यवस्था अन्तर्गतत्वेन राष्ट्रीयचिन्ताः समाहिताः कृत्वा पाठ्यपुस्तकस्य निर्माणं कृतं।
अग्रे पाठ्यचर्यायाः आधारभूतसूत्राणि मित्राणि प्रिय शिक्षकाः भवन्तः जानन्ति ज्ञातात् अज्ञातं प्रति सर्वे जानन्ति व्याकरणशिक्षणस्य यत्किमपि उद्देश्यं भवति पठनं पाठनं भवति छात्रेषु यत्किमपि वयं पाठनं कुर्मः तर्हि ज्ञातात् अज्ञातं प्रति एकं निधाय एव वयं पाठनं कुर्मः। छात्राः किं जानन्ति सर्वप्रथमं किं जानन्ति छात्राः किं जानन्ति छात्रेषु मनसि किं अस्ति सर्वप्रथमं तस्य अवलोकनम् अवश्यमेव करणीयं वर्तते। तदनन्तरं पाठनं सम्भवन्ति। यथा शर्मा महोदयेन यत् लिखितमस्ति शर्मा महोदयेन प्रातःकाले यत्किमपि लिखितं तत्र उपस्थापनेन समये शर्मा महोदयेन यत्किमपि उपस्थापनं कृतं तत्र मया लिखितमस्ति महोदयः अपि यदा पाठयति तर्हि छात्राणां पूर्वज्ञानस्य परिचयं करोति। महोदयः संवादपाठनसमये अथवा अभिनयपाठनसमये अपि पूर्वज्ञानस्य परिशीलनं करोति। छात्रस्य मनसि मानसिक स्तरस्य अपि परिशीलनं करोति। छात्राः अवगच्छन्ति अथवा न तदा अभिनयद्वारा रसविश्लेषणद्वारा स्वनाट्य प्रस्तुति करोति। एवमेव ज्ञातात् अज्ञातं प्रति अस्माभिः अस्य निष्पादनम् अस्माभिः अवश्यमेव करणीयम्। अनन्तरं मूर्तात् अमूर्तं प्रति मूर्तात् यत्किमपि दृश्यते यत्किमपि न दृश्यते तस्योपरि चिन्तनम् अपि परमावश्यकमस्ति। मूर्तात् अमूर्तं प्रति एतदर्थमेव अष्टम्यां कक्षायां दत्तमस्ति। किं दत्तमस्ति? अविश्वस्ते नाविश्वसे छात्राः सर्वाः भवन्ति। सर्वेषां प्रति सामान्यः विचारधाराः भवन्ति। सर्वेषां प्रति विश्वासं करोति। यदा छात्राणां समक्षे वयम् उपस्थापनं करिष्यामः एवमेव बहवः कथाः प्रस्तुतं करिष्यामः तर्हि छात्राः सम्यक्तया अवधानं करिष्यन्ति यत् अविश्वस्ते नाविश्वसे मूर्तात् अमूर्तं प्रति एतं निधाय पाठ्यस्य निर्माणं संजातम्। अस्थानीयात् वैश्विकं प्रति एतदर्थमेव पाठ्यपुस्तके मधुरवचनानि दत्तानि सन्ति येन अस्थानीयात् वैश्विकं भावः छात्रेषु मनसि भवेत्। पाठ्यचर्यायां ज्ञानस्य अधिगमसम्बन्धाः सिद्धान्ताः सन्ति। समालोचनात्मक दृष्टेः विकासः पाठात् अनन्तरं छात्राः सम्यक्तया कथने सर्वतया वदेत् यत् एषः पाठः उत्तमः अथवा एषः पाठः न उत्तमः आसीत्। एवमेव कथने कोऽपि तेषां मनसि किमपि व्यवधानं न भवेत्। अतः समालोचनात्मकशक्तेः छात्रेषु मनसि भवेत्। अनन्तरं स्थानीये सह समायोजनं
अस्थानीयैः सह समायोजनं मित्रैः सह समायोजनं कथं भवेत् समायोजन प्रक्रियायां छात्राः समायोजनं कथं कुर्युः छात्राः स्वमित्रैः सह समायोजनं कथं कुर्युः एतमपि विधाय पाठ्यचर्यायां निर्माणं ध्येयमस्ति विभिन्न अनुशासनेषु अंतर संबंधदर्शनं विभिन्न अनुशासनेषु अंतः संबंधदर्शनं यत् कुत्रापि छात्राः भवन्ति स्वभाववशात् उच्छृङ्खलतां करोति परन्तु किञ्चित् कालात् अनन्तरं यदा सः प्रौढ अवस्थायाम् आगच्छति तर्हि तस्य मनसि आगच्छति एषः मम पिता एषः मम भगिनी एषा मम भगिनी एषः मम भ्राता एषा मम माता एतेषां समक्षे किं करणीयं किं न करणीयं छात्राणां मनसि आगच्छति यदा पाठ्यचर्यायाः उद्देश्यं सम्पूर्णं भवति एवमेव अधिगमसिद्धान्ताः सन्ति स्वाधिगम प्राप्तिः छात्राः अधिगम प्राप्तिः कुर्युः स्वजीवने यत्किमपि पठितमस्ति तस्य निरूपणम् अपि कुर्युः येन समाजे सृजनात्मकता आगच्छेत् समाजे विकृति न आगच्छेत् ज्ञाने अन्तर्निहितसम्बन्धस्य अवगमनं ज्ञाने यत्किमपि सम्बन्धः अन्तर्निहितमस्ति ज्ञानस्य उपयोगः कथं करणीयं ज्ञानस्य को लाभः एवमेव उपस्थापनं कर्तुं शक्यते परीक्षणस्य मुक्ततायाः उपयोगिता च परिचयनम् एतदर्थम् एव अस्माभिः दातव्यमस्ति 20 अङ्काः परन्तु केचन जनाः स्वमनसि चिन्तयन्ति एषः शिक्षकः महामूर्खः अस्ति 20 अङ्काः दत्तं एषः महामूर्खः किमर्थं दत्तं 20 अङ्काः परीक्षणस्य मुक्ततायाः उपयोगिता च परिचयनम् एतदर्थमेव कोऽपि छात्रः मूर्खः न भवति मूर्खः वयं स्मः यत्र वयं तस्य हृदये तस्य जीवने का समस्या अस्ति तस्य अन्वेषणं परिशीलनं कर्तुं न अर्हन्ति एतदर्थम् एव छात्रः मूर्खः एव तिष्ठति सर्वे छात्राः सम्यक् सन्ति सर्वे छात्राः सुष्ठु सन्ति तस्य व्यवहारः अपि सुष्ठु सन्ति परन्तु यत्किमपि मया पाठितं यत्किमपि अस्माभिः पाठितं सम्यक्तया राष्ट्रीयपाठ्यचर्यायाः यत्किमपि सिद्धान्तमस्ति तेषाम् उपरि यत् ध्यानं यदि वयं दास्यामः तर्हि निश्चयेन छात्रहिताय छात्रकल्याणाय वयं कार्यं करिष्यामः तथ्यानाम् अस्थायी प्रकृतेः अवलोकनं भिन्न कालेषु भिन्न विषयेषु भिन्न पाठ्यपुस्तकेषु भिन्न पुस्तकेषु यत्किमपि तथ्यानां सङ्ग्रहणमस्ति सङ्ग्रहणं सम्भवति तेषाम् अवगमनम् अवश्यमेव अस्माभिः करणीयं येन छात्राः सम्यक्तया अवगच्छेत् अस्थानीयज्ञानेन स्थानीयपरम्परया च सह
सम्बन्धस्थापनं विद्यालये ज्ञानेन सह एतेषां संयोजनं प्रश्नकरणाय प्रोत्साहं प्रदानं तथा च नूतनप्रश्नानां कृते अवसरप्रदानं काल्पनिकदृष्टेः विकासः। प्रियमित्राणि, भवन्तः जानन्ति राष्ट्रीयशिक्षानीतौ पाठ्यचर्या सिद्धान्ताः साम्प्रतं सम्पूर्णे देशे सामान्यपाठ्यक्रमाः भविष्यति। यत् एकं सामान्यकेन्द्रं भविष्यति। सामान्यकेन्द्रे स्वतन्त्रता आन्दोलनस्य इतिहासः, संवैधानिक दायित्वानि तत्त्वानि, राष्ट्रीयस्थितायाः तत्त्वानि, लोकतन्त्रज्ञान, स्त्री पुरुष समानता, धर्मनिरपेक्षता, पर्यावरण संरक्षण, सामाजिक समानता, लघु कुटुम्बस्य महत्त्वं, वसुधैव कुटुम्बकम् इत्यस्य भावनायाः एतादृशाः विषयाः सम्भविष्यन्ति। राष्ट्रीय पाठ्यचर्यायाः एवमेव उद्देश्यम् आसीत्। स्वतन्त्रता कालात् अनन्तरम् एवमेव पाठ्यचर्यायाः सिद्धान्तम् आसीत्। तस्मिन् काले बहवः जनाः भिन्नभिन्नमतानुसारेण भिन्नभिन्नकार्येषु निरताः आसन्। एतदर्थमेव एवमेव राष्ट्रीय पाठ्यचर्यायाः सिद्धान्ताः आसन्। परन्तु साम्प्रतं को नाम पाठ्यक्रमः को नाम पाठ्यक्रमः किं पाठनीयम्? पाठ्यचर्या किं कथयति? कथं पाठनीयं, कियत् पाठनीयं, किमर्थं पाठनीयं? परन्तु पाठ्यक्रमः कथयति किं पाठनीयं। पाठ्यक्रमः कथयति किं पाठनीयं। पाठ्यक्रमस्य आधारः शिक्षासिद्धान्तः, पाठ्यविषयाः, शिक्षणबिन्दवः, बालानुभवः। एतानि चत्वारि सन्ति। शिक्षासिद्धान्तः, पाठ्यविषयाः, शिक्षणबिन्दवः, बालानुभवः पाठ्यक्रमस्य आधारः। एतेषाम् उपरि यदि वयं चिन्तनं कुर्मः तर्हि सम्यक्तया पाठ्यक्रमस्य निर्माणं सम्भविष्यति। शिक्षासिद्धान्तः किमस्ति? अज्ञात ज्ञातं प्रति, अमृतात् मूर्तं प्रति, मूर्तात् अमृतं प्रति। पूर्वमेव शिक्षासिद्धान्तः दत्तम् आसीत् मूर्तात् अमूर्तं प्रति, स्थानीयात् वैश्विकं प्रति। एवमेव आसीत् शिक्षासिद्धान्तः। पाठ्यविषयाः भवन्तः जानन्ति। देशकालपरिस्थिति अनुगुणं पाठ्यपुस्तके पाठस्य निर्माणं सम्भवति। शिक्षणबिन्दवः भवन्ति, तेषाम् उपरि अपि ध्यानं दातव्यं। बालानुभवः यत् येन बालाः अनुभवं प्राप्तं कुर्युः। पाठ्यक्रमनिर्माणः कुतः प्रारम्भः? पाठ्यक्रमनिर्माणं समये किं चिन्तनीयं वर्तते? कुतः प्रारम्भः? प्रथमं किं, पश्चात् किम्, अग्रे किम्? एवमेव यदि वयं विचारं कुर्यामः तर्हि सम्यक् पाठ्यक्रमस्य निर्माणं भविष्यति, येन छात्राः अधिकाधिकं ज्ञानं प्राप्स्यन्ति। तर्हि पाठ्यक्रमनिर्माणसमये अस्माभिः एवमेव चिन्तनम् आवश्यकमेव करणीयम्। तर्हि पाठ्यक्रमः इत्यनेन अभिप्रायः। अद्यतन मम विषयः अस्ति पाठ्यचर्यायाः
निर्माणं कथं जातं, केन निर्मितं, किमर्थं जातं, तस्योपरि मम चिन्तनम् आसीत्, मम व्याख्यानम् आसीत्। परन्तु साम्प्रतं किं प्रचलति, पाठ्यक्रमनिर्माणम्। एषा अपि तस्य भागः विद्यते। एतदर्थम् अत्र प्रस्तुतं करोमि। कुतः कारणं, प्रथमं किं, तत्पश्चात् किम्, अग्रे किम्। पाठ्यक्रमः इत्येन अनेन अभिप्रायः पाठ्यविषयाणां क्रमः इति पाठ्यक्रमः। भवन्तः दृष्टवन्तः, किं दृष्टवन्तः, पाठ्यचर्यायाः समये पाठ्यचर्यायाः विश्लेषणं किम् आसीत्, भवान् वदतु महोदय। पाठ्यचर्या किम् आसीत् महोदय, पाठ्यचर्या किम् आसीत्, वदतु। पाठ्यचर्या बच्चों को जो कुछ भी सिखाना है या जो हमारे पाठ्यक्रम है उसके अनुरूप शिक्षण पद्धति के लिए किया गया व्यवहार की पाठ्यचर्या कहलाता है। पाठ्यचर्यायाः अभिप्रायः पुनः एकवारम् अत्र पश्यन्तु। धन्यवादः महोदय, तिष्ठतु। पाठ्यानां चर्या इति पाठ्यचर्या अर्थात् आचरणविधि व्यवहारः च। आचरणे व्यवहारे छात्रः किञ्चित् कालात् अनन्तरं 14 वर्षात् अनन्तरं सः भवेत्। एतं विधाय पाठ्यचर्यायाः निर्माणं सर्वकारेण मम जनेन निर्मितं कृतं। परन्तु साम्प्रतं पाठ्यक्रमः इत्युक्ते किं, पाठ्यविषयाणां क्रमः इति पाठ्यक्रमः। पाठ्यविषयाणां क्रमः कथं भवेत्, किं भवेत्, किमर्थं भवेत्, अग्रे किं भवेत्, पूर्वं किं भवेत्, एवमेव विचारं कृत्वा पाठ्यक्रमनिर्माणं करणीयं। पाठ्यविषयाणां क्रमः इति पाठ्यक्रमः एषः प्रायः पाठ्यबिन्दूनां उल्लेखनं करोति। आङ्ग्लभाषायाम् एषः पाठ्यक्रमः सिलेबस् इति कथ्यते। प्रायः पुस्तकं साधनरूपेण भवति। पाठ्यपुस्तकं साधनरूपेण भवति। प्रायः एषः परीक्षायाः आधारः अपि भवति। भारते पाठ्यक्रमस्य निर्धारणं प्रायः सर्वकारेण राष्ट्रीय शैक्षणिक अधिगम द्वारा भिन्न शिक्षा बोर्ड इत्यनेन द्वारा एव क्रियते। साम्प्रतं पाठ्यक्रमस्य स्वरूपं किम् अस्ति अस्माभिः अवश्यमेव ज्ञातव्यम्। त्रिमित्राणि शिक्षायाः लक्ष्योद्देश्य परिपूर्यते पाठ्यक्रमः एव मुख्यभूतः भवति। शिक्षायाः लक्ष्योद्देश्य परिपूर्यते। यः शिक्षायाः लक्ष्य उद्देश्य परिपूर्यते सः एव पाठ्यक्रमः। एतस्य पाठ्यक्रमनिर्माणस्य केचन सिद्धान्ताः भवन्ति। ते सिद्धान्ताः भागद्वये विभक्ताः। पाठ्यक्रमस्य सिद्धान्ताः द्वे भागे विभक्ताः। प्रथमम् आन्तरिकपक्षः, अनन्तरं बाह्यपक्षः। आन्तरिकपक्षे के विषयाः वयं सर्वप्रथमं विचारं कुर्यामः। शोधस्यता, विषयसम्बन्धित चित्राणि, उद्देश्यपूर्ण अभ्यास, स्तरानुगुणता, विषय संबंधता,
भाषाधिकारवर्धनं भाषाशुद्धि व्यवस्थितक्रमः मूल्याङ्कनम्। प्रियमित्राणि, आन्तरिकपक्षे वयम् एवमेव दर्शयामः। यदा यदा नवम्यां कक्षायां प्रथमपाठः किमस्ति? नवम्यां कक्षायां प्रथमपाठः किमस्ति? अविवेकः परमापदां पदम्। नवम्यां कक्षायां यदा छात्राः गच्छन्ति तर्हि प्रायशः अधिकांशतः छात्राः अविवेकिरूपेण कार्यं कुर्वन्ति। एतदर्थमेव विवेकजागरणाय तत् दत्तमस्ति। किं दत्तमस्ति? प्रियछात्राः, ध्यानेन अवगच्छन्तु यत् अविवेकः परमापदां पदम्। सप्तम्यां कक्षायामपि अस्ति अविवेकः परमापदां पदम्। यस्मिन् वर्षे ते भवन्ति ते अविवेकिरूपेण वार्तालापं करोति, अविवेकिरूपेण व्यवहारमपि कुर्वन्ति, ते अविवेकिरूपेण किमपि कुत्रापि करोति। एतदर्थम् एतेषां सर्वासां यत्किमपि शिक्षा सम्यक् भवेत् अस्योपरि अस्माभिः ध्यानं दातव्यमस्ति। पाठ्यक्रमनिर्माणसमये स्वोद्देश्यता विषयसम्बन्धी चित्राणि भवेत्, उद्देश्यपूर्णाभ्यासः भवेत्, अस्त्रानुगुणता विषयसम्बद्धता भाषाधिकारवर्धनं भाषाशुद्धि व्यवस्थितक्रमः मूल्याङ्कनम्। अन्ते अत एव दत्तम् अस्ति मूल्याङ्कनप्रश्नाः। यत्र डू इट् योर्सेल्फ तद् लिखितं भवति। छात्राः कुत्रापि पञ्चश्लोकाः चयनं कृत्वा लिखन्तु। परन्तु प्रायशः मया दृश्यते यत्र छात्राः त्यजन्ति, मया दृष्टमपि रांचीमण्डले अपि मया दृष्टं, धनवादप्रदेशे अपि मया दृष्टं यत् छात्राः तत् न पूरीकुर्वन्ति। किं यत् स्वयमेव अन्वेषणं करोतु, स्वयमेव तत् लेखनं करोतु। अस्माभिः अवश्यमेव ध्यानं दातव्यमस्ति। तर्हि अग्रे पश्यतु, वायुपक्षे के विषयाः भवेयुः। पाठ्यक्रमे वायुपक्षे विषयाः भवेयुः। के भवेयुः? विद्यालयभवनं, प्रशासनं, शिक्षकाः, छात्रस्तरः, वातावरणं, प्रकोष्ठाः, कालावधि, विद्यालय सामग्री मूल्याङ्कनं। वायुपक्षे एतेषां निदर्शनं भवति। छात्रैः निदर्शनं क्रियन्ते। पाठ्यक्रमे अपेक्षितानि मूल्यानि व्यक्तित्वमूल्यानि, सामाजिकमूल्यानि, राष्ट्रीय अन्तर्राष्ट्रीय मूल्यानि। पाठ्यक्रमे अपेक्षितानि मूल्यानि। पाठ्यक्रम यदा वयं निर्माणं कुर्मः तर्हि व्यक्तिमूल्याङ्कनं भवेत्, सामाजिकमूल्याङ्कनं भवेत्, राष्ट्रीय अन्तर्राष्ट्रीय मूल्याङ्कनं भवेत्। एतेषाम् अपि विचारम् अवश्यमेव करणीयम्। पाठ्यक्रमे यत्किमपि अपेक्षितानि मूल्यानि सन्ति। सर्वप्रथमं प्रामाणिकता, कर्तव्यपरायणता, वैज्ञानिकदृष्टि,
शारीरिक श्रम प्रतिनिष्ठा आत्मनिर्भरता आशावादिता उत्तरदायित्व भावना साहसिकता ध्येयनिष्ठा वैचारिक दृष्टिः चिंतन क्षमता एतानि मूल्यानि आवश्यकानि सन्ति येन छात्रेषु छात्रजीवने प्रामाणिकता आगच्छेत् यत् अहं यत्किमपि पठामि तत् सम्यक् पठामि यत्किमपि अहं जानामि तत् सम्यक् जानामि कर्तव्यपरायणता इति विषये यत् किमपि कार्यं शिक्षकैः दातव्यमस्ति तत्र छात्राः निष्ठया कर्तुं तत्पराः भवेयुः कर्तव्यपरायणता छात्रेषु आगच्छेत् वैज्ञानिक दृष्टि भवेत् शारीरिक श्रम प्रतिनिष्ठा भवेत् आत्मनिर्भरता भवेत् आशावादिता अपि भवेत् उत्तरदायित्व भावना साहसिकता ध्येयनिष्ठा वैचारिक दृष्टिः चिन्तनक्षमता एतेषां संवर्धनं सम्यक्तया भवेत् छात्रैः तर्हि अग्रे पश्यन्तु पाठ्यक्रमे अपेक्षितानि मूल्यानि पूर्वमेव मया अस्माभिः दृष्टं यत् मूल्यानि किं किं भवेयुः पाठ्यक्रमे अपेक्षितानि मूल्यानि तदनन्तरं अग्रे पाठ्यक्रमे सहयोगः पाठ्यक्रमे अपेक्षितानि मूल्यानि अग्रे अपि अस्ति सहयोगः सहयोगः योगेन सह मिलित्वा छात्राः कार्यं कुर्युः अत एव परियोजना कार्यमपि तादृशं दातव्यमस्ति यत् भवन्तः संस्कृतशब्दकोशस्य निर्माणं कुर्वन्तु एकतः 10 क्रमाङ्कतः यः कोऽपि छात्राः सन्ति ते अ इति अक्षरोपरि शब्दानां चयनं करिष्यति तत् लेखनं करिष्यति अनन्तरम् एवमेव आ इ ई एवमेव एतेषां शब्दानां चयनं यदि छात्राः करिष्यन्ति तर्हि सहयोगभावनायाः निष्पादनं सम्भविष्यति एतदर्थं मया प्रतीयते यत् नूतन यत्किमपि पाठ्यक्रमः भवेत् तत्र अवश्यमेव परियोजनाकार्ये दातव्यमस्ति शब्दकोशनिर्माणं संस्कृतशब्दकोशस्य निर्माणं मम एषः परामर्शः अस्ति आदेशः नास्ति यत्र छात्राः शब्दानां प्रति जिज्ञासु भवेयुः छात्राः शब्दानां प्रति यदि जिज्ञासु भविष्यन्ति तर्हि निश्चयेन छात्रहिताय छात्रस्य मनसि छात्राणां मनसि किम् आगमिष्यति यत् एषः शब्दः मया पूर्वमेव श्रुतः एतत् शब्दः मया पूर्वमेव श्रुतः एतदर्थम् अस्य अर्थः एवमेव भविष्यति एवमेव तस्य जीवने अपि उदारतायाः प्राणिदया परधर्मसहिष्णुता भाषासहिष्णुता सांस्कृतिक विषये गौरवादर भावना समानता एकता मानवता एतेषां मूल्यानां विकासः निश्चयेन सम्भविष्यति छात्रस्य जीवने गणतन्त्रे आस्था भविष्यति देशप्रेम भावना अपि भविष्यति धर्मनिरपेक्षता या भावना भी भविष्यति राष्ट्रीय संसद सुरक्षा प्रादेशिक संकीर्णतायाः परित्यागः अपि भविष्यति अनेकायाम् एकायाः भावः अपि आगमिष्यति राष्ट्रीयता वसुधैव कुटुम्बकं भावना अपि आगमिष्यति एतेषां मूल्यानां यदि छात्रेषु अवगमनं सम्भविष्यति
तर्हि निश्चयेन छात्राः समाजे राष्ट्रे कुत्रापि यदि गच्छन्ति तत्र स्वकीय विद्यालयस्य स्वकीय मातुः पितुः नाम संवर्धनं करिष्यन्ति। पाठ्यचर्या पाठ्यक्रमः व्याकरणात्मकः साहित्यात्मकः भवेत्। गतिविधयः पद्धतयः मूल्याङ्कन प्रक्रिया पाठ्यचर्यायां सम्भविष्यन्ति। एतदर्थं पाठ्यचर्यायाः आधारभूतं तत्त्वमस्ति संस्कृतमयं वातावरणं संस्कृतपरिवेशः। एतदर्थं संस्कृतपरिवेशार्थम् अस्माभिः अवश्यमेव ज्ञेयमस्ति सरससुबोधामि सुमनोज्ञा सरससुबोधामि सुमनोज्ञा ललिता हृदया रमणीया ललिता हृदया रमणीया अमृतवाणी संस्कृत भाषा अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। तो इस तरह से एवमेव वयं यदि छात्राणां समक्षे संस्कृतमयं वातावरणं कुर्यामः तर्हि संस्कृतपरिवेशः निर्माणं सम्भविष्यति। पाठ्यचर्यायाः आधारभूतं तत्त्वम् एवमेव अस्ति। एतदर्थं साम्प्रतं भवन्तः जानन्ति त्रिभाषा सूत्राणि आगतानि सन्ति। यत् वयं मिलित्वा त्रिभाषायां अध्ययनं करिष्यामः। त्रिभाषायाः स्मरणं ध्यानं वयं करिष्यामः, अवगमनमपि करिष्यामः। एतदर्थं निष्कर्षः अस्ति यत् न केवलं पाठ्यक्रमः दस्तावेजः अस्ति। प्रियमित्राणि, भवन्तः ध्यानेन स्वकीयमनसि अवगच्छेयुः यत् पाठ्यक्रमः दस्तावेजः अस्ति न, अपि तु शिक्षायाः दर्शनं लक्ष्यं पथप्रदर्शकः च अस्ति। अस्य द्वारा निश्चितं भवति यत् बालकाः कथं चिन्तयन्ति, कथं ज्ञानीयुः, कथम् उत्तमान् नागरिकान् भवेयुः। एवमेव पाठ्यचर्यायाः उद्देश्यं पूरितं भवति। प्रियमित्राणि, पुनः एकवारं प्रार्थनां करोमि यत् यत्किमपि वयं पाठयामः, वयं कक्षासु पाठयामः, अस्माभिः सर्वदा स्वकीय मनसि चिन्तनं करणीयं वर्तते यत् छात्राः समुत्सुकाः भवन्ति किमपि पठनार्थं, किमपि ज्ञानार्थं समुत्सुकाः भवन्ति। तस्मिन् समये कदापि तेषाम् उत्साहनं निरुत्साहनम् अस्माभिः न करणीयं। सदैव उत्सुक छात्राणां कृते भिन्न प्रकारेण भिन्न विषयाणाम् उपस्थापनम् अस्माभिः अवश्यमेव करणीयं। येन छात्राः सम्यक्तया ज्ञानं प्राप्य समाजे राष्ट्रे च सम्यक् नैतिकमूल्यानां विकासं कुर्युः। तथा च अन्तिम समये पुनः एकवारं निवेदनं करोमि यत् भवन्तः यत्किमपि यत् प्रदर्शितं
मया प्रदर्शितं तत्तु वाट्सप् मध्ये कथम् अस्ति न वा सर्वेषां पार्श्वे अस्ति तर्हि प्रतिदिनम् अथवा मासे अथवा षड्मासे एकवारम् अवश्यमेव अवलोकनं कुर्वन्तु येन स्वकीय मनसि स्वकीय जीवने ज्ञानसम्वर्धनं भवेत् एषा मम आशा अस्ति एषा मम प्रार्थना अस्ति येन स्वस्थसमाजस्य निर्माणं भवेत् स्वस्थ राष्ट्रस्य विकासः भवेत् धन्यवादः पुनर्मिलामः धन्यवाद नंदन जी महोदय।